ओम नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। अथ सप्तमोऽध्याय श्रीसूतवाच अथर्ववेत्समन्तश्च शिष्यमध्यापयस्वकां संहितां सोऽपिवध्याय वेददर्शाय चोक्तवान् शोक्लाय निर्ब्रह्मबलिर्मोदोष विपलायने वेददर्शिष्य शिष्यास्ते पथ्यशिष्यात्नथो शृणो कुमुदश्न गोब्रह्मन् जाजलिश्चाप्य अथर्ववेत् बभ्रो शिष्योऽथाङ्गिरसः सेन्दवायन एव च अधीयेतां संहिते द्वे सावर्ण्याद्यास्तथा परे नक्षत्रकल्पशान्तश्च कश्यपाङ्गिरसादयः एते आधर्वणाचार्याः शृणु पौराणिकान् मुने त्रय्यारुणे कश्यपञ्च सावर्णेरकृतवृणः वैशम्पायन हारीतो षड्वे पौराणिका इमे अध्रियन्त व्यासशिष्यात् संहितां मत्पितर्मुखात् एकैकामहमेतेषां शिष्या सर्वाः समध्यगां कश्यपोऽयं च सावर्णी रामशिष्यो कृतवृणः अधीमहे व्यासशिष्या चतस्रो मूलसंहिताः पुराणलक्षणं ब्रह्मन् ब्रह्मर्षिभिनिरूपितं शृणुष्वबद्धमाश्रित्य वेदशास्त्रानुसारतः सर्गो स्यात् विसर्गश्च वृत्तिरक्षान्तराणि च वंशो वंशानुचरितं संस्था हेतुरुपाश्रया दशभिर्लक्षणैर्युक्तं पुराणं तद्विदो विदुः केचित् पञ्चविधं ब्रह्मन् महदल्पव्यवस्थया अव्याकृतगुणक्षोभान् महतस्त्रीवृतोद्यमा भूतमान्द्रियार्थानां सम्भवः सर्ग उच्यते पुरुषानुगृहीतानामेतेषां वासनामयः विसर्गोऽयं समाहारो बीजात् बीजं चराचरं मृत्युर्भूतानि भूतानां चराणामचराणि च कृतास्वेन नृणां तत्र कामचोदनया विवा रक्षा च तावतारेह विश्वस्वानि युगे युगे त्र्यं मर्तर्षि देवेषु हन्यन्ते ये स्त्रिति दिशा मन्वन्तरं मनुर्देवा मनुपुत्रासुरेश्वरा ऋषियोषावताराश्च हरे षड्विधमुच्यते ग्राज्ञां ब्रह्मप्रसूतानां वंशाश्रयकालिकोऽन्वयः वंशानुचरितं तेषां वृत्तं वंशधराश्चे नैमित्तिको प्राकृतिको नित्य आत्यन्तिको लयः संस्थेतिक विप्रोक्ता चतुर्दश स्वभावतः हेतुर्जीवस्व सर्गादेरविद्याकर्मकारणः कारकः यं चानुशयनं प्राहुरव्याकृतमता परे व्यतिरेकान्वयो यस्य जाग्रस्वप्नसुषुप्तिषु मायामेषु तद्ब्रह्म जीववृत्तिस्वभावेषु पदार्थेषु यथाद्रव्यं सन्मात्रं न रूपनामसु बीजादिपञ्चदान्तासु व्यवस्थासु यथायुतं विरमेत यदाचित्तं हित्वा वृत्तित्वं स्वयं योगेन वा तदात्मानं वेदिहाय न वर्तते एवं व्यतिरेकान्वयो यस्य जाग्रस्वप्नसुप्तिषु मायामेषु तद्ब्रह्म जीववृत्तिस्वभावेषु पदार्थेषु दाद्रव्यं सन्मात्रं रूपनामसु बीजादिपञ्चदान्तासु व्यवस्थासु यथायतं विरमेत यदाचित्तं हित्वा वृत्त्रयं स्वतं योगेन वा यदात्मानं वेदिहाय न वर्तते एवं लक्षणलक्ष्याणि पुराणानि पुराविधः मुनियोष्टादशप्राहुः क्षल्लकानि महान्ति च ब्राह्मं पाद्मं वैष्णवं च शैवं लिङ्गं सकारुणं नारदीयं भागवतम् आग्नेयं स्कान्दसंहितं भविष्यं ब्रह्मवैवर्तं मार्कण्डेयं स्वभावनं वाराहं मात्स्यं कौर्म्यं च ब्रह्माण्ड्य षट् ब्रह्मन्यदं समाख्यातं शाखाप्रणयनं मुने शिष्यप्रशिष्याणां ब्रह्मतेजोभिवर्धनं जयश्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धसप्तमोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओं नमो अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय अष्टमोऽध्याय शौनकवाच सूतजीवचरं साधो वदनो वदतां वरतमस्य पारे भ्रमतां नृणां त्वं पारदर्शनः आहोश्चिरायुषमसिं मृकण्डतनयं जनाः यह कल्पान्ते उर्वरितो येन ग्रस्तमिदं जगत् स वा अस्मत्कुलोत्पन्नः कल्पयेऽस्मिन् भार्गवर्षव नैवादनापि भूतानां सम्प्लवः कोऽपि जायते एक एवार्णवे ब्राह्मणं ददर्श पुरुषं किल वटपत्रपटेतोकं शयानं त्वेकमद्भुतम् एष न संशयो भूयान् सूतकौतूहलं विना तं नश्चन्ति महायोगिन् पुराणेष्वपि सम्मतः। श्रीसुतवाच प्रश्नस्त्वया महर्षेयं कृतो लोकभ्रमापः नारायणकथा यत्र गीताकलिमलापः प्राप्त्वा दुयाते संस्कारो मार्कण्डेयः पितुक्रमात् छन्द्यांशधीत्य धर्मेण तव स्वाध्याय संगता बृहत्प्रतधरः शान्तो जटिलो बल्कलाम्बरः बिभ्रत्कमण्डलं दण्डम् उपवीतं समेखलं कृष्णाजनं साक्षसूत्रं कृशाश्वं नियमर्ध्वये अग्न्यर्कगुरुविप्रात्मस्वर्चयन् सन्धियोर्हरें सायं प्रातः सुगुरवे वेक्षमाह्यत्यवाक्यतः बहुजय गुरुमनुज्ञातः सकृन्नो चेतुशोभितः एवं तपस्वाध्याय परो वर्षाणामयुतायुतम् आराधयन् ऋषिकेशं यज्ञमृत्युं सुदुर्जयं ब्रह्मा भृगोर्भगो भवो दक्षो ब्रह्मा पुत्राशय
परेन्द्रदेव पितृभूतानि तेना सन्नति विस्मिताः इत्थं बृहद्व्रतधरस्तपस्वाध्यायसङ्गमे दध्यावतोक्षजं योगी ध्वस्तक्लेशान्तरात्मना तस्यैवं युञ्जतश्चित्तं महायोगेन योगिना व्यतीयाय महान् कालो मन्वन्तरषडात्मकः एतत्पुरन्दरो ज्ञात्वा सप्तमेऽस्मिन् कलान्तरे तपोवशङ्कतो ब्रह्मन्नारे वेतद्विघातनं गन्धर्वाप्सरसकामं वसन्तमलयानिलो मुनये प्रेषयामास रजस्तोकमदो यथा ते वै तदाश्रमं जग्मर्हिमाद्रे पार्श्वोत्तरे पशुभद्रा नदी यत्र चतुराख्या च शिलाविभो तवाश्रमपदं पुण्यं पुण्यद्रमलताविषं पुण्यद्विजकुलाकीर्णं पुण्यामलजलाशयम् मत्तभ्रमरसङ्गीतं मत्तकोकिलकूजितं मत्तबर्हिणटाटोपं मत्त्वद्विजकुलाचलं वायो प्रविष्ट आदाय हिमनिर्जरशीकरान् समनोभि परिषक्त भवावत्तं भयन् स्मरन् ओच्चन्द्रन् शावक्त्र प्रबालस्तवकालिभिः ओ गोपद्रमलताजालेस्तत्रासीत् कुसुमाकरः अन्वीयमानो गन्धर्वैर्गीतवादत्रयूथकैः अदृश्यात्तात चापेषु स्वस्त्रीयूथपतिं स्मरः हत्वाग्निं समपासीनं ददर्श शक्रकिङ्करः मौलिताक्षं दुरादर्शं मूर्तिमन्तमिवानलं नृतस्तस्य पुरतस्त्रियोथो गायका जगो मृदङ्गवीणापणवेर्वाद्यं चक्रोर्मनोरथं सन्नदेस्त्रं स्वधनुषी कामः पञ्चमुखं तदा मध्वर्मनो रजस्तोक इन्द्रभृत्यावकम्पयन् क्रीडन्त्या पञ्चकस्थल्या कन्दुकैस्तनघोरणात् वृषमद्विग्नमध्याय केशविस्त्रंसदस्रजः एतस्ततो भ्रमदृष्टे चलन्त्या अनुकन्दुकं व्यायुर्जहार तद्वास सूक्ष्मं त्रुटितमेखलं विषसर्ज तदा बाणं मत्वा तं स्वजितं स्मरः सर्वं तत्रा भवान्मोघ मनीषस्य यथोद्यमः स त इत्थमवकर्वन्तो मुनस्तस्तेजसाम्ने दह्यमाना निवर्वृत्यो प्रबोध्याहिमवार्वका इतीन्द्रानुचर्यब्रह्मन् दर्शितोऽपि महामुनिः यन्नगाधमो भावं न तच्चित्तं स्व दृष्ट्वा निस्तेजसं कामं स्वगणं भगवान् सुराट् स्वत्वानुभावं ब्रह्मर्षे विस्मयं समगात्परं तस्यैवं युञ्जतश्चित्तं तपस्वाध्यायसंगमे अनुग्रहायाविरासीन् नरनारायणो हरिः तौ शुक्ल कृष्णनवकञ्जलोचनो चतुर्भुजोरो रभवल्कलाम्बरो पवित्रपाणि उपवीतकं त्रिवत्कमण्डलं दण्डव्रजं च वैणवम् पद्माक्षमालामुतजन्तुर्माजनं वेदं साक्षात्तपैव रूपिणो तपत्तडिद्वर्णपिशङ्गरोचसा परांशो दधानो विविधर्षधार्चितो देवे भगवतो रूपे नरनारायणा पुरुषे दृष्टोत्थायादरेणोच्चैर् ननामाङ्गेन दण्डवः तत्सन्दर्शनानन्दनिवृत्तात्मेन्द्रियाशयारष्टरोमास पूर्णाक्षो नसेः तावदीक्षितं वृत्थाय प्राञ्जलिप्रज्ञ औत्सुक्यादाश्लेषन्नव नमो नम इतीशानो बभाषे गद्गदाक्षरः तयोरासनमादाय पादयोरमनज्जसा अर्हणेनानुलेपेन धूपमाल्यैरपूजयत् सुखमासनमासीनो प्रसादाभिमुखो मनिः पुनरानम्य पादाभ्यां गरिष्ठाभितब्रवीत् श्रीमार्कण्डेयवाच किं वर्णे तव विभो यद्वीरितोऽसौ संस्पन्दते तमनुवाङ्मन इन्द्रियाणि स्पन्दन्ति वै तनुभृतात्मजसर्वयोश्च स्वस्यापथा विभजतामशिवाबन्धुमूर्ति इमे भगवतो भगवंस्त्रिलोक्या क्षेमाय तापविरमाय च मृत्युजित्वे नानाविवर्ष बितुमन्यतनुर्यथेदं षष्ट्वा पुनर्गस्य सर्वमिवोर्णनाभिः तस्यावितु स्थिरचरे सदरङ्ग्रिमूलं यस्तं च कर्मगुणकालरजः स्पृशन्ति यद्वै स्तवन्ति नरमन्ति यजन्तभीक्ष्णं ध्यायन्ति वेदहृदया मुनियस्तदाप्ते नान्यं त्वदा तवाङ्घ्र्युपनायादपवर्गमूर्तेः क्षेमं जनस्य परितोऽभ्य ईश विद्मः ब्रह्मा बिभेत्यलमतो दुपरार्धकृष्ण कालस्य ते किमुत तत्कृतभौतिकानां तद्वे भजामृतधियस्तव पादमूलं हित्वेदमात्मच्छदिगजात्मगुरो परस्य देहाद्यपार्थमसदन्त्यमभिज्ञमात्रं बिन्देतते तर्हि सर्वमनीषितार्थं सत्त्वं रजस्तमैति शुद्धवात्मतन्तो मायामयः स्थितिलयोदयहेतवश्च लीलाधृता यद्यपि सत्त्वमयि प्रशान्ते नान्ये नृणां व्यसनमोहभयस्याभ्यां तस्मात् तवे भगवन्न तथावकानां शुक्लां ननं त्वदयितां कुशला भजन्ति यत्स्वातुताः पुरुषरूपमशन्ति सत्त्वं लोको यतो भयमतात्मसुखं न जात्न्यं तस्मै नमो भगवते पुरुषाय भूम्ने विश्वाय विश्वगुरुवे परदेवताय नारायणाय ऋषये नमलो ऋषये च नरोत्तमाय हंसाय संयतगिरे निगमेश्वराय यं वै न वेदविदथा क्षपतेर्विमद्भिः संत सखेषु सुयद्विदक्पतेषु तन्माया प्रथमति सौ एव साक्षादाद्यस्तवाखिलगुरोरुपसाद्यवेदं यद्दर्शनं निगमात्मरः प्रकाशं वह्यन्ति यत्र कवयोपजरापजन्त तं सर्ववादविषप्रतिरूढशीलं वन्दे महापुरुषमात्मनिगूढगोधं यजश्रीमद्भागवतमहापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे श्रीराधाकृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरिर्योऽयं कीर्तये
यदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय नमोऽध्याय। श्रीसूतवाच संस्तुतो भगवानित्यं मार्कण्डेयेन धीमता नारायणो नरसखा प्रीत आह भगवद्भां। श्रीभगवानुवाच भो भो ब्रह्मर्षिवर्यासि श्रद्धा आत्मसमाधिना मयि भक्त्यानपायन्या तपस्वाध्याय संगमे। वयं ते परिदुष्टा स्म त्वद्बृहद्ब्रतचर्या वरं हृदये प्रतीच्छ भद्रं ते वरदेशादभीप्सदं। श्रीश्रुवाच जं ते देवदेवेश प्रपन्नार्तिहराच्युत वरेणे तावदालं नो यद्भवान् समदर्श्यत। गृहीत्वा जादयो यस्य श्रीमत्पादाब्जदर्शनं मनसा योगभक्त्वेन स भवान्मेक्षगोचरः। अथाप्यं वजपत्राक्ष पुण्यश्लोकशिखामणे द्रक्ष्यमायं या श्लोकः सपालो वेदसद्बदां। श्रीश्रुतवाच यतैडतोर्चतः कामं कृष्णा भगवान् मदे तथैति सस्मयं प्रागात् बदर्याश्रमीश्वर तमेव चिन्तयन्यर्थं ऋषि आश्वाश्रम सह बसज्ञर्क सोमाम्बो भुवायो वेदात्मसु ध्यायन् सर्वत्र च हरिं भावद्रव्येन पूजयत्। क्वचित् पूजां सस्मार प्रेम प्रसरसंप्लतः तस्यैकदा विगुश्रेष्ठ पुष्पभद्रातटे मुनेः उपासीनस्य सन्ध्यायां ब्रह्मन् वायुरभून् महान्तं चण्डशब्दं समुदीरयन्तं बलाहक अन्नभवत्कराला अक्षस्तुभिष्टा मोचस्तडिद्भिः स्वनन्त उच्चैरभिवर्षधाराः ततो विदृश्यन्ति चतुसमुद्रा समन्ततः क्ष्मा तलमाग्रसन्तः समीरवेगो मृभिरोग्नक्रः मया भयावर्तकवीरघोष अन्तर्बहिश्चाद्विरतिद्युभिकरे शतरुदाभिरुपतापितं जगज्जगर्विधं वीक्ष सहात्मना मुने जलाप्लुताक्ष्मां विमना समत्रशात् तस्येमद्वीक्षतोर्मिभीषण प्रभञ्जनागुर्नितवार्मणवापूर्यमाणो वर्षद्भिरद्मदेव क्षामप्यदा द्वीपवर्षाद्विसमं सक्ष्मान्तरिक्षं सदिवं सभागणं त्रैलोक्यमासे सहतिग्विराप्लुतं स एष एवर्भरितो महामुनि बभ्राम विक्षप्य जटाजडान्धवात् छट्टट्परीतो मकरेस्तमिङ्गले रूपत्रितो बीचनभस्वतार्धः तमश्च पारे पतितो भ्रमन्दशो न वेदकं गां च परिश्रमेशतः। क्वचिद्गागतो महावर्ते त्रिलेस्ताडितः क्वचिद् यादोऽभिवर्क्षते क्वापि स्वयमानोन्निघातुभिः क्वचित् शोकं क्वचिन्मोहं क्वचित् दुःखं सुखं भयं क्वचिन्मृत्युमवाप्नोति व्याधादिभिरुतादृतः। आयुतायुतवर्षाणां सहस्राणि स्तानि च व्यतीयुर्भमतस्तस्मिन् विष्णुमायावृतात्मनः स कदाचित् भ्रमस्तस्मिन् पृथिव्या ककुतिद्विजः न्यग्रोधबोधं ददृशे फलपल्लवशोभितं प्रागुत्तरश्यां शाखायां तस्यापि ददृशेषं श्यानं पर्णवटके त्रिशन्तं प्रभयातमः महामरकदश्यामं श्रीमद्वदनपङ्कजं कम्बुग्रीवं महोरस्कं सुनासं सुन्दरभ्रुवं श्वासे जलकाभातं कम्बुश्रीकर्णदामृडं भद्रमादरभाषे सश्रोणायतसदास्मृतं पद्मगर्भारुणापाङ्गं यद्यासावलोकनं श्वासे यद्बलि संविघ्न निम्ननाभिदलोदरं चारवङ्गोलभ्यां पाणिभ्यामन्नीय चरणाम्बुदं मुखेन धाय विप्रेन्द्रोदयन्तं वीक्षमिस्मतः तद्दर्शनात् भीतपरिश्रमो मुदा प्रोत्फुल्ल यत्पद्मविलोचनाम्बुज प्रहष्टरोमाद्भुतभावशङ्कदा पृष्ठं पुरस्तं प्रसारबालकं तावच्छिशोर्वे श्वस्तेन बालवः स्वन्तशैलं मशको यथा विश तत्राप्यतो निस्तमचष्टकृष्णसो यथा पुरा मुह्यदतीव विस्मृतः खमुरोदसी भगणानद्रसागरान् द्वीपान् सवर्षान् गगुबसुरासुरान् वनानि देशान् सरितपुराकरान् खेटान् व्रजानाश्रमवर्णवृत्त्यः महान्तिभूतानि यतभौतिकान्यस्वकालं च नानायुगलकल्पकल्पनं यथा किञ्चिदन्यद्व्यवहारकारणं ददर्श विश्वं सदिवाभासदं विमालयं पश्वहां च तां नदीं निजाश्रमं तत्र शीनपश्यत विश्वं विपश्यत् सवसता च शौर्वे बर्हिर्निरस्तो न्यपतल्लयाब्दो तस्मिन् पृथिव्या ककुतिप्रौढं भटं च तत्पर्णपुटेशयानं तोकं च तत्प्रेम स्वधास्मतेन निरीक्षतोपाङ्गनिरीक्षणेन अथ तं बालकं वीक्ष नेत्राभ्यां दृष्टं हृदि अभ्ययादादि संक्लिष्ट परिशक्तिमदोक्षजं तावत्स भगवान् साक्षात् योगाधीशोगाशयः अन्तर्दधीर्षे सद्यो यथेहानीश निर्मताय तामन्वथ भटो ब्रह्मन् शैलं लोकसंप्लवः तिरोधाय क्षणादश्य स्वाश्रमे पूर्ववस्यतः जयश्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे मायादर्शनं नाम नवमोऽध्यायः। राधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वां नरः संकल्पास्तस्य सद्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। दशमोऽध्यायः। श्रीसुतवाच स एवमनुभूयेदं नारायणविनिर्मितं वैभवं योगमायास्तमेव शरणं ययो मार्कण्डेयवाच प्रपन्योऽस्मङ्ग्रे मूलं ते प्रपन्नाभयदं हरे यन्मायापि बुधा मुह्यन्ते ज्ञानकाशया। सूतवाच तमेवं निवृतात्मानं वृषेण विपर्यटन् रुद्राण्या भगवान् रुद्रो ददर्शस्वगणे वृत अथो मा तं वृषं वीक्ष गिरिशं समभासत पश्चिमं भगवन् विप्रं निभृतात्मेन्द्रियाश्रयं निभृतोद यशभ्रातं वातापायथार्णवं कौरवस्य तपः साक्षात् संसद्यं सद्दतो भवान्। श्रीभगवानुवाच नैवे सत्याश स क्वापि ब्रह्मर्षिर्मोक्षमप्यत भक्तिं परां भगवती लब्धवान् पुरुषेभ्ये अथापि सम्वदिष्यामो भवान्येतेन साधुना अयं हि परमो लाभो नृणां साधु समागमः। सूतवाच इत्युक्त्वा तं वेयाय भगवान् स सतां गतिः ईशान सर्वविद्यानाम् ईश्वर सर्वदेहिनां
तयोरागमनं साक्षात् ईशयोर्जगदात्मनो न वेदरुद्धते वृत्तिरात्मानं विश्वमेव च भगवान् सदभिज्ञाय ग्रीष्मयोगमाय आवेश्यत्याकाशं वायुश्चन्द्रमिवेश्वरः आत्मन्यविश्वं प्राप्तं तडित्पिङ्गजटाधरं त्यक्षं दशभुजं प्रांसमद्यन्तमेव भास्करं व्याघ्रचर्माम्बरधरं शूलखड्वाङ्गचर्मभिः अक्षमालाडमरु ककबालासुधनो स्वः बिभ्राणं स साभातं विचक्षयति विस्मृतः किमिदं कुत एवेति समाधेर्विरतो मुनिः नेत्रे उन्मील्य तदृशे शकटं सोमयागतम् रुद्रं त्रिलोके गुरुं ननाम श्रेषा मुनिः तस्मै सपर्यां वेदा सगणाय सहो मया स्वागतासन वाद्यार्घगन्धसद्दुग्धूपदीपकै आहस्यात्मानुभावेन पूर्णकामश्यते विभो करवाम किमीशयान येन धम्यव्रतं जगत् नमः शिवाय शान्ताय सत्त्वाय प्रमदाय च रजोजषेप्य घोराय नमस्तभ्यं तमोजसे सूतवाच एवं सतस भगवान् आदिदेव सदां गति परदुष्टप्रसन्नात्मा प्रयसंस्तमभाषत श्रीभगवानुवाच ब्रह्मणेश्वर कामं वरदेशावयं त्रय अमोघं दर्शनं येषां मर्त्यो यत्पिन्दते परं ब्राह्मणा साधुभासान्ता निःशृङ्गा भूतवत्सला एकान्तभक्ता अस्मासु निर्वैरा समदर्शना सलोकालोकबालास्तान् वदन्त्यर्चन्त्युपासते अहं च भगवान् ब्रह्मा स्वयं च हरिरीश्वर न ते मय्यच्युते ये च विधामन्यविचक्षते नात्मनश्च जनस्यावै तद्यस्मान् वयमीमहि जयं यानि तीर्थानि न देवाश्चिनोज्जतः ते पुनन्तृकालेन यूयं दर्शनमातृता ब्राह्मणेव नमस्यामो यस्मद्रूपं त्रयीमयं बिभ्रत्यात्मसमाधान तपः स्वाध्यायसंगमे श्रवणादर्शनाद्वापि महापातकिनोऽपि वः शुद्धेरन्यन्त्यजास्यापि किमु सम्भाषणादिभिः सुतवाच इति चन्द्रललामस्य धर्मगुह्योपरिङ्गतं वचो मताय नमर्शन्नात्रप्यत्कर्णयो पिबन् सचरं माया विष्णु भ्रामितकर्षदो वृषम् शिववाकमृतध्वस्तक्लेशपञ्जस्तमप्रभे श्रीश्रुवाच अहो ईश्वरलीलेयं दुर्विभाव्या शरीरिणाम् अयन्नवन्ते शतव्यानि स्तवन्ते जगदीश्वराः धर्मं ग्राहयितं प्राह प्रवक्तारश्च देहिनाम् आचन्त्यरनुमोदन्ते क्रियमाणं स्तवन्ति च एतावता भगवतः स्वमायामय पृथिवी न दृश्येतानुभावास्तिर्मायिन कुहकं यथा सृष्ट्वेदं मनसा विश्वम् आत्मानानो प्रविश्य गुणे कुर्वद्विराभाति कर्तेव स्वप्नदृग्यथा तस्मै नमो भगवते त्रिगुणाय गुणात्मने केवलाय द्वितीयाय गुरुवे गुह्यमप्युते कम्रणेन परं भौमन् वरं त्वद्वरदर्शभात् यद्दर्शनात् पूर्णकाम सत्यकामपमान् भवेत् वरमेकं ऋणेथापि पूर्णात् कामाभिवर्षणा भगवत्यच्युतां भक्तिं तत्परेषु तथा त्वयि श्रीसुतवाच इत्यर्चतो विष्टुतश्च मुनिना सूक्त्यागरा तमावगात् सर्वया चाभिनन्दतः कामो महर्ष सर्वोऽयं भक्तिमास्त्वमदोक्षये आकल्पान्तादिशः पुण्यमजरामरता यथा ज्ञानं त्रैकालिकं ब्रह्मन् विज्ञानं च विरक्तमात् ब्रह्मवर्चस्वनो भूयात् पुराणाचार्यता स्तुते सूतवाच एवं वरांसमुने दत्त्वा गात्रक्षीश्वर देव्यै तत्कर्म कथयान्ननुभूतं पुरावनाय्यो सोऽप्यवात् महायोग महिमा भार्गवोत्तमे विचरत्यधुनाप्यद्य हरावेकान्ततां गतः अनुवर्णितमेतत्ते मार्कण्डेयस्य धीमता अनुभूतं भगवतो माया वैभवमद्भुतम् एतत् केचित् विद्वांसो माया संस्कृतिमात्मनः अनाद्यावर्तितं नृणां कादाचत्कं प्रचक्षते य एवमेतत् भृगुवर्यवर्णितं रथाङ्गपाणिरनुभाभावितं संस्रावयेत संशृणुयात्तावभो तयोर्न कर्माशय संस्कृतिर्भवेत् जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धदशमोऽध्यायः श्रीराधा गोविन्दचरणार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम् ॐ नमो भगवते वासुदेवाय एकादशोऽध्याय श्री शौनकोवाच अथेममर्तं पृच्छामो भवन्तं भवित्तमं समस्ततन्त्रराद्धान्ते भवान् भागवततत्त्ववित् तान्त्रिकापरिचर्यायां केवलस्य श्रियपते अंगोपांगयथाकल्पं कल्पयन्ति यथा च ये तन्नो वर्णय भद्रं ते क्रियायोगं भवत्सदां येन क्रियानेपुणेन मर्त्यो यायादमर्त्यतां श्रीसुतवाच नमस्कृत्य गुरुन् वक्षे विभूतिर्वैष्णवीरवि या प्रोक्ता वेदतन्त्राभ्याम् आचार्ये पद्मजाद्भिः मायाद्यैर्नवविस्तत्त्वे सविकायमयो विराट् निर्मितो दृश्यते यत्र स चत्के भुवनत्रयम् एतद्वै पौरुषं रूपं भूपादद्योषरानव नाभिसूर्योक्षिणीनासे बाह्योक्षकर्णो दशा प्रभो प्रजापति प्रजननमवानो मृत्युदीर्षदः तद्वाहवो लोकपाल मनश्चंद्रो भ्रुवो यमः लज्जोत्तरोधरो लोभो जन्तुः दन्त्वा ज्योत्स्नास्मयो ब्रह्म रोमाणि पुरः भुम्नो मेघाः पुरुषमूर्धजा यावानयं वे पुरुषो यावत्या संस्थयामितः तावान् सा वे महापुरुषो लोकसंस्थया कौस्तुभव्यपदेशेन स्वात्मज्योतिर्विभक्तिजा सप्रभा सत्तत्प्रभाव्यापिनी साक्षात् श्रीवत्समरसा विभो स्वमायाम्बरमालाख्यां नानागुणोय गुणमयीं दधात् भासच्छन्दोमयं पीतं ब्रह्मसूत्रं त्रिवित्स्वरं विभर्ति सांख्यं योगं च देवो मकरकुण्डले मौलिं पदं पारमेष्टं सर्वलोकभयांकरम् अव्याकृतमनन्ताख्यम् आसनं यद्दिष्टदा धर्मज्ञानादिविरयुक्तं तत्त्वं
सत्वं पद्मामिहोच्यते ओजसः बलयुतं मुख्यतत्त्वं गदां दधात् अपां तत्त्वं दरवरं तेजस्तत्त्वं सुदर्शनं नमो नभो निभं नभस्तुत्तमशिं चर्मतमोमयं कालरूपं धनुषाङ्गं तथा कर्ममये शुधिम् इन्द्रियाणि शरानाहोराकुतीरस्य सन्दनं तन्मात्राण्यश्चाभिभक्तिं मुद्रयार्थक्रियात्मना मण्डलं देवजनं दीक्षा संस्कारात्मनः परिचर्या भगवता आत्मनोदृतक्षया भगवान् भगशब्दार्थं लीलाकमलमद्वहन् धर्मं यश च भगवाश्चामरभ्यजने भजत् आतपत्रं तु वैकुण्ठं द्विजाधामाकतो भयं त्रिवेद्वेदः सुवर्णाख्यो यज्ञं भवति पुरुषम् अनपायिनि भगवती श्री साक्षादात्मनो हरे विश्वक्षेणस्तन्त्रमूर्ति विदितपार्षदादिपनन्दादयष्टद्वास्ताश्च तेणिमाद्य हरिर्गुणा वासुदेव सङ्कर्षण प्रद्युन्म पुरुषस्वयम् अनिरुद्ध इति ब्रह्मन् मूर्तिव्यूहो विधीयते स विश्वेस्तेजस प्राज्ञस्तुरीय इति वृत्तिभिः अर्थेन्द्रियाश्रयज्ञानिर्भगवान् परिभाव्यते अङ्गोपाङ्गयधा कल्पिर्भगवास्तश्चतुष्टयम् विभर्ति स्म चतुर्मूर्ति भगवान् हरीश्वर द्विजऋषभ स एष ब्रह्म योनि स्वयं दृग स्वमहिम परिपूर्ण मायया च स्वै तदा श्रुतिहृदिपादत्याख्यायानावृताक्ष विविध विनिरक्तस्तत्परेरात्मलब्ध्य श्रीकृष्ण सखकृष्ण सभावनिद्रव्राजन्यवंशदेहन नपवर्गवीर्यः गोविन्द गोपवनिता व्रजभित्तगीता तीर्थाश्रवश्रवणमङ्गलवाहिभृत्यान् इदं कल्प्योत्थाय महापुरुषलक्षणा तच्चत्तः प्रेतोजत्तः ब्रह्मवेदगुहाशयं सौनकवाच शको यदा भगवान् विष्णुराता शृण्वते सौरोगणो मासि मासि नानावसितत्तका तेषां नामानि कर्माणि संयुक्तानामधीश्वरे ब्रूहिणः श्रद्धानानां व्यूहं सूर्यात्मनो हरे श्रुतवाच अनाद्य विद्या विष्णुरात्मनः सर्वदेहिनां निर्मतो लोकतन्त्रोऽयं लोकेषु परिवर्तते एक एव हि लोकानां सूर्यात्मादिकृतधरी सर्ववेदक्रियामूल ऋषिभिर्बहुतः कालोदेशक्रियाकर्ता करणं कार्यमागमावतव्यं फलमिति ब्रह्मन् नवदोक्तो जयाचिरः मध्वासु द्वादशसु भगवान् कालरूपधिक्त लोकतन्त्राय चरति पृथक् द्वादशभिर्गणैः धाताकृतस्थलीहेतिर्वासुकीर्तकिन्मने पुलस्त्यस्तं रेरतिं मधुमासं नयन्तमे हरिमापुलहोथोजा प्रेति पुञ्जकस्थले नारदः पक्षनीरश्च नयन्ते ते स्माधवं मित्रोत्रिः पौरुषेयोतो दक्षको मेनकाः रथस्वन देह्येते शुक्रमासं नयन्तमे वसिष्ठो वर्णोरम्भा सहजन्यस्तथाहो शुक्रश्चित्रस्वनश्चैव शुचिमासं नयन्तमे इन्द्रो विश्वावसुश्रोता एलापत्रसुधाङ्ग्रा प्रम्लोचा राक्षसो वर्यो नभो मासं नयन्तमे विवश्वानुग्रसेनश्च व्याघ्र आसारणो भृगो अनम्लोचा शङ्खपालो नवस्याख्यं नयन्तमे पूषा धनञ्जयो वात सुषेण सुरुचिस्तथा घृताचे गौतमस्येति तपोमासं नयन्तमे घृतोर्वर्चा भरद्वाज पर्जन्यसेन चित्तधा विश्वेरावतश्चैव तपस्याख्यं नयन्तमे अथांशोकस्य वस्त्राख्य ऋतशेनस्ततोर्वशे विद्युच्छत्रमहाशङ्खः सहमासं नयन्तमे भगस्फुर्जोरिष्टने मे रोण आयुष्यमं पञ्चमः कर्कोटकः पूर्वचित्ति पश्वमासं नयन्तमे तुष्टारिचीकतनिः कम्बलश्चतुलोत्तमा ब्रह्मपेतोत शतजित् धृतराष्ट्रशम्भरा विष्णोरश्वतरोरम्भा सूर्यवर्चासुतोजेद्विश्वामित्रमकापेत ऊर्जमासं नयन्तमे एता भगवतो विष्णुरादित्यस्य विभूतया स्मृतं सन्देहो नृणां हिरन्त्यङ्यो दिने दिने द्वादशस्यापि मासेषु देवो षड्भिरश्च वै चरन् समन्तात्तनुते परत्रयः च सन्मते सामर्यो जुर्विस्तल्लिङ्गे ऋषयः संस्तुवन्यतम् अथर्वांश्च प्रगायन्ति नृत्यं तप्सरसो कृतः उन्नयन्ति रथं नागा ग्रामण्युरथयोजगा चोदयन्ति रथं पृष्ठे निरताबलशालिना बालकल्या सहस्राणि षष्टिब्रह्मर्षयो मलः पुरतो विमुखं यान्ति स्तवन्ति स्तुतिभिर्विभम् एवं यनादिनधनो भगवान् हरिरीश्वर कल्पे कल्पे स्वमात्मानं विह लोकानवत्यजः जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्ध्यादित्यगुह्यपुराणं नाम एकादशोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वं नरः संकल्पास्तस्य सद्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। द्वादशोऽध्यायः सूतवाच नमो धर्माय महते नमः कृष्णाय वेदसे ब्राह्मणेभ्यो नमस्कृत्य धर्मान् वक्षे सनातनान् एतद्वः कथितं विप्रा विष्णोश्चरितमद्भुतं भवद्भिर्यदहं पृष्टो नराणां पुरुषोचितम् अत्र संकीर्तितः साक्षात् सर्वपापहरो हरिनारायणो ऋषिकेशो भगवान् सततां पदे अत्र ब्रह्मपरं गुह्यं जगतः प्रवाप्यं ज्ञानं चतुर्वाख्यानं प्रोक्तं विज्ञानसंयतं भक्तियोगसमाख्यातो वैराग्यं च तदाश्रयं पारीक्षितमवाख्यानं नारदाख्यानमेव च प्रायोपवेश राजर्षिर्विप्रशापात् परीक्षितः शुकश्च ब्रह्मर्षवस्य संवादश्च परीक्षितः योगधारणयोत्क्रान्ति संवादो नारदाजयो अवतारानुगीतं च सर्गः प्राधानिको कृतः विदुरोद्धव संवादः क्षत्रिमैत्रेयो सदा पुराणसंगता प्रश्नो महापुरुषसंस्थितिः ततः प्राकृतिकः सर्गः सप्तव्यकृतिकाश्चेत् ततो ब्रह्माण्डसम्भूतिर्वैराजः पुरुषो यतः कालश्च स्थूलसूक्ष्मस्य गतिः पद्मसमद्भवा भवोद्धरणेम्भोधिर्हिरण्याक्षपदो यथा
ऊर्ध्वतिर्यकभागसर्गो रुद्रसर्गस्तथैव च अर्धनारी नरस्यात् यतः स्वायम्भुवो मनः शतरूपा च या स्त्रीणाम् आद्या प्रगतिरुत्तमा सन्तानो धर्मपत्नीनां कर्दमस्य प्रजापते अवतारो भगवतः कपिलस्य महात्मना देवहूत्याश्च संवादः कपिलेन च धीमता नवब्रह्मसमुत्पत्तिर्दक्षयज्ञविनाशनं ध्रुवस्य चरितं पश्चात् प्रथो प्राचीनवर्ष नारदस्य च संवादस्ततः प्रेयव्रतं द्विजा नाभिस्ततोऽनुचरितं वृषभस्य भरतस्य च द्वीपवर्षसमुद्राणां गिरिनद्योपवर्णनं ज्योतिश्चक्रस्य संस्थानं पातालनरकस्थितिः दक्षजन्म प्रजेतोभ्यः तत्पुत्रीणां च सन्तति यतो देवासुरनरास्तर्यं न खगादयः त्वाष्टस्य जन्मनिधनं पुत्रयोश्च द्वितीर्तिजः दैत्येश्वरस्य चरितं प्रह्लादस्य महात्मनः मन्वन्तरानुकथनं गजेन्द्रस्य विमोक्षणं मन्वन्तरावतारस्य विष्णोर्हयश्रादयः कौरवं धान्वन्तरं मात्स्यं वामनं च जगत्पदे क्षीरोदपथनं तद्वत् अमृतार्थे दिवोकसां देवासुरमहायुद्धं राजवंशानुकीर्तनम् इक्ष्वाकुजन्म तद्वंशः सद्यन्नस्य महात्मनः विलोपाख्यानमत्रोक्तं दारोपाख्यानमेव च सूर्यवंशानुकथनं शशादाद्यान्नगादयः स्वकन्यं चात सर्याते ककुस्तस्य च धीमतः खड्वाङ्गस्य च मान्धातु सौभरेशकरस्य च रामस्य कौशलेन्द्रस्य चरतं किल्बिषापहं निमेरङ्गपरित्यागो जनकानां च सम्भवः रामस्य भार्गवेन्द्रस्य नक्षत्रकर्णं भव एलस्य सोमवंशस्य यातेर्नहुषस्य च दौष्यन्तिर्भरतस्यापि शान्तनोस्तस्वतस्य च यातिर्ज्येष्ठपुत्रस्य यदोर्वंशोऽनुकीर्तितः यत्रावतीर्णो भगवान् कृष्णाख्यो जगदीश्वर वासुदेव गृहे जन्म ततो वृद्धश्च गोकुले तस्य कर्माण्यपाराणि कीर्तिदान्यसुरद्वश पूतनासुपयपानं शकटोच्चाटनां शिशो तृणावर्तस्य निष्पेषस्तथैव वकवत्सयो धेनुकश्च सहभ्रातु प्रलम्बस्य च संशय गोपानां च परित्राणां दावाग्निपरिसर्पता दमनं कालयस्याहिर्महाहेनन्दमोक्षणं व्रतचर्यातु कन्यानां यत्र दुष्टच्युतो व्रते प्रसादो यज्ञपत्नीभ्यो विप्राणां चानुदापनं गोवर्धनोद्धारणं च शक्रस्य सुरभिर्ता यज्ञाभिषेकं कृष्णस्य स्त्रीभिः क्रीडाचरात्रिषु शङ्खचूडश्च दुर्बुद्धिर्वधोरिष्टस्य केशना क्रूरागमनं पश्चात् प्रस्थानं रामकृष्णयोः स्त्रीणां विलापस्य मथुरालोकनं तथा गजमुष्टिकचाणूरकंसादीनां च योवधाः मृतस्याननं सूनोः पुनः सान्दीपनिर्गुरो मथुरायां निवसता यदुचक्रस्यत्प्रियं कृतमद्धरामाभ्यां युतेन हरणाद्विजा जरासन्धसमानीते सैन्यस्य वसुबधः घातनं यवनेन्द्रस्य कुशस्थल्यान्वेषणम् आदानं पारिजातस्य सुधर्मायासुरालयात् रुक्मिण्याहरणं युद्धे प्रमथ्य दुषदो हरे हरस्य जृम्भणं युद्धे बाणस्य भजगन्तनां प्राग्ज्योतिषपतिं हत्वा कन्यानामहरणं च चैत्रपौण्डुकसाल्वानां दन्तवक्रस्य दुर्मते शम्बरोद्विदपीठो मुरः पञ्चजनादयः माहात्म्यं च वदस्तेषां वाराणस्यास्य दाहनं भारावतरणं भूमिर्निमित्ते कृत्य पाण्डवान् विप्रशापापदेशेन संहारशुक्लस्य च उद्धवस्य संवादो वासुदेवस्य चात्मधार्यद्या यत्रात्मविद्यायखला प्रोक्ता धर्मविनिर्णयः ततोमर्त्यपरित्याग आत्मयोगानुभावतः योगलक्षणवृत्तिश्च कलो नृणामवप्लवः तत्रविधश्च प्रलय उत्पत्तिस्त्रिविधा तथा देहत्यागश्च राजर्षे विष्णुरातश्च धीमतः शाखाप्रणयनं ऋषे मार्कण्डेयस्य षट्कदा महापुरुषविन्यासः सूर्यस्य जगदात्मनः यदि चोक्तं निजश्रेष्ठा यत्पृष्टोहम्यास्मि वा लीलावतारकर्माणि कीर्तिदानि सर्वशः पतितस्कृताश्चार्तु चत्वा वापवृषो वृजन् हरे नमः इत्यच्चर्मुच्यते सर्वपातकात् संकीर्तमानो भगवानन्तः श्रुतानुभावो विष्णुं हि पुंसां प्रविश्य चित्तं विधुनोत्यशेषं यथा तमोर्को भ्रमिवातिवातः मृषाग्रस्ता सतीरसत्कथा न कथ्यते यद्गुणदा गुण भगवान् तदुक्षजः तदेव सत्वं तदेव मङ्गलं तदेव पुण्यं भगवद्गुणोदयं तदेव रम्यं रुचिरं नवं नवं तदेव शश्वन् मनसो महोत्सवं तदेव शोकार्णवशोषणं नृणां यदुत्तमश्लोकेशो न गीयते न तद्वचश्चित्रपदं हरिदेशो जगत्पवित्रं प्रगणीतकरचेत् तद्वाङ्गतीर्थं नतोऽंससेवितं यत्रा च तस्तत्र हि साधवो मला सहवाग्विसर्गो जनतागसम्प्लवो यस्मिन् पदश्लोकमवद्यवत्यपि नामान्यनन्त्यशैशङ्कितानि ये शृण्वन्ति गायन्ति गृह्णन्ति साधवः निष्कर्मप्यच्युतभाववर्जितं न शोभते ज्ञानबलं निरञ्जनं कुतः पुनः शश्वतभद्रमीश्वरे नैर्पदं कर्म यदप्युनोत्तमं यशस्व्यामेव पशुश्रमो प्रवर्णाश्रमाचारतपस्रुतादिषु अविस्मृति श्रीधरपादपद्मयोर्गुणानुबाधश्रवणादिभिर्हरे अविस्मृति कृष्णपदारविन्द्यो क्षणोत्य भद्राणि समं तनोति च सत्त्वशुद्धिं परमात्मभक्तिं ज्ञानं च विज्ञानविरागयुक्तं यूयं द्विजाग्र्यावत भूरिभागा यच्च स्वदात्मन्यखिलात्मभूतं नारायणं देवमदेवमीशमजस्रभावा भजता विवेश अहं च संस्मारितात्मतत्त्वं श्रुतां पुरा मे परमर्षिभक्त्वात् प्रायोपवेशो निपदे परीक्षतः सदस्य श्रीणामहतां च शृण्वताम् एतद्वाकृतं विप्रा कथयनयोरुकर्मणः महात्म्यं वासुदेवस्य सर्वास्वविनाश्यम् एवं श्रावयन् नित्यं यामक्षणमन्यधि श्रद्धावान् यो न शृणुयात् पुनत्यात्मानमेव स द्वादश्यामेकादश्यां वा शृण्वन् आयुष्यवान् भवेत् पठत्यनुष्णन् प्रेतस्ततो भवत्यपातके पुष्करे मथुरायां च द्वारवत्यां यदात्मवान् उपोच्चसङ्गतामेतां पठित्वा मुच्यते भया देवतामुनयः श्रद्धा पितरो गुणवो नृप यच्छन्ति
रामान् गणतः शृण्वतो यस्य कीर्तनात् रजो यजुंसि सामाने दजो दित्यानुविन्दते मधुकुल्या कृतकुल्या पयकुल्या च तत्फलं पुराणसङ्गतामेताम् अधीत्य प्रेतोद्विजः प्रोक्तं भगवदायत्तु तत्पदं परमं व्रजेत् विप्रोदित्याप्नुयात् प्रज्ञां राजन्योततिमेखलां वैश्वनिधिपतित्वं च शूद्रः शुद्धेतपातकात् कलिमलसंहति कालनोऽखिलेषु हरिरितरत्र न गीयते वीक्षणम् इहत पुनर्भगवान् शेषमूर्तिः परिपठितोऽनुपदं कथाप्रसङ्गै तमहमजमनन्तमात्मतिथ्यं जगतोदयस्ति संयमात्मशक्तिं द्युपते विरजशक्रशङ्कराद्ये दुर्वशतस्तवमच्युतं नतोऽस्मि उपजतनवशक्तिभिः स्वात्मन्युपरचतस्रजङ्गमालयाय भगवतोपलब्धिमात्रधाम्ने सुरऋषभाय नमः सनातनाय स्वसुखनिवृत्तचेतास्तद्वदस्तान्यभावपितृचरिलीलाकृष्टसारस्तदीयं व्यतनुतकृपया यस्तत्त्वदीपं पुराणं तमखिलप्रजनघ्नं व्याससूनं नतोऽस्मि श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे द्वादशस्कन्धार्थनिरूपणं नाम द्वादशोऽध्यायः श्री राधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने क्लेशनाशाय गोविंदाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वं नरः संकल्पास्तस्य सद्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। त्रयोदशोऽध्याय श्रीसुतवाच यं ब्रह्मा वरुणेन्द्ररुद्रमरुत स्तुन्वन्ति देव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुसुरासुरगणा देवाय तस्मै नमः। पृष्ठे भ्राम्यदमन्दमन्दरगिरि ग्रावाग्रकण्डूयना निद्रालोकमठाकृतेर्भगवतः श्वासानिलापान्तुव यत्संस्कारकलानुवर्तनवशाद्वेलानिभेनाम्भसां यातायातमतन्द्रितं जलनिधेर्नाद्यापि विश्राम्यति। प्राणसंज्ञासम्भूतिमस्य वाच प्रयोजने दानं दानस्य माहात्म्यं पाठादेष्वनिबोधता। ब्राह्मं दशसहस्राणि पाद्मं पञ्चोनषष्ठ च श्रीवैष्णवं त्रयोविंश चतुर्विंशतिसेवकं दशाष्टो श्रीभागवतं नारदं पंचविंशति मार्कण्डं नववायं च दश पंच चतुर्शतं चतुर्दश भविष्यं स्यात् तथा पंचशतानि च दशाष्टो ब्रह्मवैवर्तं लिङ्गम् एकादशेवतु चतुर्विंशति बाराहम् एकाशीतिसहस्रकं स्कान्दं शतं तथा चैकं वामनं दशकीर्तितं कौरवं सप्तदशाख्यातं मात्स्यं चतुर्दश एकोनविंशतात् सौपर्ण्यं ब्रह्माण्डं द्वादशैवतु। एवं पुराणसन्दुहः चतुर्लक्ष उदारतः तत्रष्टादशसहस्रं श्रीभागवतमिष्यते। इदं भगवता पूर्वं ब्रह्मणेनाभिपङ्कजे स्थिताय भववीताय कारुण्यात् सम्प्रकाशितम् आदिमध्यावसानेषु वैराग्याख्यानसंयोगं हरिलीलाकथाव्रातमृतानन्दे तत्सत्सुरं सर्ववेदान्तसारं यद् ब्रह्मात्मैकत्वलक्षणं वस्त्वद्वितीयतन्निष्ठं कैवल्यैकप्रयोजनं प्रोष्ठपद्यां पौर्णमास्यां हेमसंज्ञसमन्वितं ददाति यो भागवतं स याति परमां गतिं राजन्ते तावदन्यानि पुराणानि सदां गणे यावन्न दृश्यते साक्षात् श्रीमद्भागवतं परं सर्ववेदान्तसारं हि श्रीभागवतमिष्यते। तत्र सामर्थ्यतप्तस्य नान्यत्र स्याद्रते क्वचित् निम्नगानां यथा गंगा देवानामच्युतो यथा वैष्णवानां यथा शम्भो पुराणानामिदं तथा क्षेत्राणां चैव सर्वेषां यथा काशी अनुत्तमा तथा पुराणव्रातानां श्रीमद्भागवतं द्विजा। श्रीमद्भागवतं पुराणममलं यद् वैष्णवानां प्रियं यस्मिन् पारमहंसमेकममलं ज्ञानं परं गीयते तत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यमाविष्कृतं तत्शृण्वन् विपठन् विचारणपरो भक्त्या विमुच्येन्नर कस्मै येन विभासितोऽयमतुलो ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिणा योगीन्द्राय तदात्मनाथ भगवद्राताय कारुण्यत तत्शुद्धं विमलं विशोकमभृतं सत्यं परं धीमहि। नमस्तस्मै भगवते वासुदेवाय साक्षिणेय इदं कृपया कस्मै व्याचचक्षे मुमुक्षवे योगीन्द्राय नमस्तस्मै शुकाय ब्रह्मरूपिणे संसारसर्पदष्टं यो विष्णुरातममुमुचत् भवे भवे यथा भक्तिपादयोस्तव जायते तथा कुरुष्व देवेश नाथस्त्वं नो यतः प्रभो नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणवदुःखशमनस्तं नमामि हरिं परं। यजश्रीमद्भागवते महापुराणे वैयासख्याम् अष्टादशसहस्रायां पारमहंस्यां संहितायां द्वादशस्कन्धे त्रयोदशोऽध्यायः श्रीराधा गोविन्दचरणार्पणमस्तु। त्वदीयं वस्तु गोविन्द तुभ्यमेव समर्पये तेन त्वदङ्घ्रिकमले रतं मे यच्छ शाश्वतीं। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। आवतारो हरिर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सद्यन्ति स याति परमां गतिं। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वरः।